श्रीः श्रीमते रामानुजाय नमः। जय जय देवी दुर्गा देवी चरणं कनकदुर्गा देवी चरणं। श्रीदेवी महात्म्यम् अथ कीलकस्तोत्रम्। ॐ अस्य श्रीकीलकमन्त्रस्य शिवऋषिः अनुष्टुप् छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थं सप्तशती पाडाङ्गत्वेन जपे विनियोगः। ॐ नमः चण्डिकायै। मार्कण्डेय उवाच ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सोमातधारिणे। सर्वमेतद्विजानीयान् मन्त्राणामभिकीलकं सोऽभिषेममवाप्नोति सततं जप्यतत्परः। सिद्ध्यन्त्युच्चाटनादीनि कर्माणि सकलान्यपि एतेन स्तुवतां देवीं स्तोत्रवृद्देन भक्तितः। न मन्त्रो नौषधं तस्य न किञ्चिदपि विद्यते विना जप्येन सिद्ध्येतु सर्वमुच्चाटनादिकम्। समक्राण्यपि सेत्स्यन्ति लोकसङ्गामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वै चण्डिकायास्तु तच्च गुह्यं चकारसगा समाप्नोति स पुण्येन तां यदा वह्निमन्त्रणां सोऽभिक्षेममवाप्नोति सर्वमेव न संशयः। कृष्णायां वा चतुर्थस्यामष्टम्यां वा समाहितः तदाति प्रतिगृह्णाति नान्यदैषा प्रसीदति। इत्थं रूपेण कीलेन महादेवेन कीलितम्। यो निष्कीलां विधायिनां चण्डीं जपति नित्यसखा स सिद्धस्य गणस्सो अथ गन्धर्वो जायते ध्रुवं न चैवापाडवं तस्य भयं क्वापि न जायते। नापं मृत्युवसंयादि मृते च मोक्षमाप्नुयात्। ज्ञात्वा प्रारम्भ्य गुर्वेद ह्यगुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पूर्णमिदं प्रारभ्यते बुधैः। இதோட 11 ஸ்லோகாஸ் முடிஞ்சுது.
सर्वं श्रीकृष्णार्पणमस्तु. अडियेन् रामानुजदासन्. लोका समस्ता सुखिनो भवन्तु. सर्वे जना सुखिनो भवन्तु.